नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः एकविंशतितमः श्लोकः अहमत्र पठामि। वेदाविनाशिनं नित्यं य एनमजमव्ययं कथं स पुरुषः पार्थ कं घातयति हन्ति किम्। अथ श्लोकस्य अस्य पदच्छेदः। वेद अविनाशिनं नित्यं यः येनम् अजम् अव्ययं कथं स पुरुषः पार्थ कं घातयति हन्ति किम्। अथ श्लोकस्य अस्य अन्वयः। हे पार्थ, यः येनं नित्यम् अव्ययम् अजम् अविनाशिनं वेद सः पुरुषः कं कथं हन्ति तथा कं घातयति। अनन्तरं श्लोकस्य अस्य सारांशः। भो अर्जुन, यः येनम् आत्मानं वृद्धिरहितम् अक्षयं जन्मरहितं नाशरहितं च जानाति सः पुरुषः कथं कं हन्तुं ज्ञातुं च शक्यते। अस्य श्लोकस्य सारांशः अयमेव। धन्यवादः।